नमः संस्कृताय पुनरेकवारं स्वागतम् अभिनन्दनं सर्वेषां सर्वासां च। हलन्त शब्दानां तृतीया प्रयोगाः। कृष्णः सुहृदा सुदाम्ना सह मिलति। गोपः कृष्ण बलरामाभ्यां सुहृद्भ्यां सह क्रीडति। महाभारते कृष्णः सुहृद्भिः पाण्डवैः सह आसीत्। प्रियमित्राणि, वयं ध्यानपूर्वकं पठामः। ध्यानेन यत्र ध्यानं तत्र ज्ञानं, विना ध्यानेन ज्ञानं न सम्भवति। अतः ज्ञानाय किम् अपेक्षते? उत्तरं वदन्तु। ध्यानं। किम् अपेक्षते? ज्ञानाय ध्यानम् ध्यानम् अपेक्षते, आवश्यकं ध्यानम् आवश्यकमस्ति। अत्र सुहृत् शब्दः वयं जानीमः, दकारान्तः। यतोहि सुहृत् सुहृदौ सुहृदः अन्तिमे द, अतः दकारान्तः। किन्तु सुहृत् सुहृदौ सुहृदः वयं पूर्वं पठितवन्तः, प्रथमा विभक्तिं पठितवन्तः। सुहृदं सुहृदौ सुहृदः द्वितीया विभक्तिमपि वयं पठितवन्तः। अद्य वयं तृतीया विभक्तेः अभ्यासं कुर्मः। यथा अत्रापि अस्ति हलन्त शब्दानां तृतीया प्रयोगाः। तर्हि हलन्त शब्दः अस्ति एव सुहृत् दकारान्तः। तृतीयायां सुहृदा भवति, सुहृदा। द्विवचने सुहृद्भ्यां। यदा एकः पुरुषः भवति तस्य कृते तृतीयायां सुहृदा प्रयोगः भवति। किन्तु यदा पुरुषद्वयस्य वार्ता यदा भवति, जब दो पुरुष की बात भवति, समझ रहे हैं ना, होती है पुरुषद्वयस्य यदि वार्ता भवति तर्हि द्वाभ्याम् अर्थात् सुहृद्भ्याम्, यदि बहवः सन्ति तर्हि सुहृद्भिः। सुहृदा सुहृद्भ्यां सुहृद्भिः। अत्र सुहृदा कथम् अभवत्? यतोहि अत्र अव्ययपदमस्ति सः। सः अस्ति, अतः तृतीया विभक्तेः प्रयोगः। तो वयं सहयोगे तृतीया विभक्तेः प्रयोगं कुर्मः। सहयोगे कस्याः विभक्तेः प्रयोगः भवति? तृतीया विभक्ति तृतीया प्रयोग विभक्ति। भवति। अत्र सः अस्ति, तर्हि कृष्णः केन सह? प्रश्नः किं? तृतीया प्रश्नापि भवति, केन सह, है ना? सः अस्ति, अतः केन सह? कः को के, कं को कान्, केन काभ्यां कै। एक वचने केन, द्विवचने काभ्याम्, बहुवचने कै। प्रश्नः अपि कर्तव्यः, प्रश्ननिर्माणम् आवश्यकं। कथं प्रश्नः निर्मातव्यः इति अस्माभिः ज्ञातव्यं। तो सुहृदा सह, पुनः अस्ति सुहृद्भ्यां सह, पुनः पाण्डवैः सह। तो किन्तु पाण्डवैः कैः पाण्डवैः? तो सुहृद्भिः पाण्डवैः सुहृद्भिः। सह। विशेष अस्ति पाण्डवैः, विशेषणम् अस्ति सुहृद्भिः। तर्हि कृष्णः केन सह मिलति? कृष्णः सुहृदा सुदाम्ना सह मिलति। गोपः काभ्यां सह क्रीडति? गोपः कृष्ण बलरामाभ्यां सुहृदभ्यां सह क्रीडति। महाभारते कृष्णः कैः सह आसीत्? महाभारते कृष्णः सुहृद्भिः पाण्डवैः सह आसीत्। आम्, मित्राणि आसन् एते पाण्डवाः, अतः पाण्डवैः सह पाण्डवपक्षे, पाण्डवपक्षे कृष्णः। अतः कृष्णः कृष्णमित्राणि, मित्राणि अर्थात् सुहृदः, सुहृदः अर्थात् बहुवचने सुहृद्भिः। तृतीया विभक्तो सः अस्ति, अतः सुहृद्भिः। तर्हि पाण्डवैः, सुहृद्भिः पाण्डवैः सह महाभारते कृष्णः आसीत्। राज्ञा, राजन शब्दः नकारान्तः, पुल्लिङ्ग शब्दः। राजा राजानो राजानः, राजानं राजानो राज्ञः। तृतीया एकवचने वयं वदामः राज्ञा। किमर्थम् अभवत्? यतोहि अत्र सः अस्ति, सः अस्ति। सः अस्ति, अतः राज्ञा सह राज्ञी उपविशति। अतः राज्ञी स्त्रीलिङ्ग शब्दः। तर्हि प्रश्नः कथं? का उपविशति? राज्ञा सह का उपविशति?
तर्हि राज्ञा सह रागी राज्ञी उपविशति। भविष्यति। राज्ञा एकवचने, द्विवचने राजभ्यां सह के सन्ति? राजभ्यां सह सैनिकाः सन्ति। सैनिकाः सन्ति। राजा द्वयम् अस्ति अत्र। राजा अत्रापि चित्रे राजा दृश्यते। आम्। तर्हि चित्रे द्वौ राजानौ दृश्येते। अतः द्वौ यदि दृश्येते तर्हि तृतीयायां राज्ञा अत्र एकः राजा, तर्हि राज्ञा राजभ्याम् बहवः यदा भवन्ति तर्हि तृतीया बहुवचने राजभिः। राजभिः सह कः शोभते? राजभिः सह चक्रवर्ती शोभते। चक्रवर्ती शोभते। राजा मन्त्रिणा सह विमृशति। राजा केन सह विमृशति? राजा मन्त्रिणा सह विमृशति। राजा काभ्यां सह उपविशति। राजा मन्त्रिभ्यां सह उपविशति। राजा कैः सह परिवेष्टितः अस्ति। परिवेष्टितः अस्ति। राजा मन्त्रिभिः परिवेष्टितः अस्ति। तर्हि मन्त्री इति शब्दः अत्र कीदृशः शब्दः? नकारान्तः। नकारान्तः। मन्त्री मूलशब्दः। मन्त्री, मन्त्रिणो, मन्त्रिणः, मन्त्रिणं, मन्त्रिणो, मन्त्रिणः। वयं पूर्वं पठितवन्तः प्रथमा विभक्तिं द्वितीया विभक्तिं, किन्तु अद्य अस्माकं तृतीया विभक्तेः पाठनं प्रचलति। तर्हि सहयोगे तृतीया विभक्तेः प्रयोगः भवति। अतः मन्त्रिणा सह राजा विमृशति। विमृशति अर्थं जानाति? विमर्शं करोति। विमृशति अर्थात् विमर्शं करोति। विमर्शं करोति। शोभनम्। अग्रे चलामः। लेखनस्य आवश्यकता नास्ति, अग्रे चलामः। मरुता है न, स्त्रीलिंग शब्दानां प्रयोगः प्रचलति इदानीं। मरुता कंपते वृक्षः। वृक्षः कथं कंपते? मरुता कंपते। बहु भिन्न भिन्न प्रकारेण प्रश्नं कर्तुं शक्नुमः। मरुता कः कंपते अथवा वृक्षा कथं कंपते न। तो मरुता मरुद्भ्यां। मरुता अर्थात कः? मरुत् शब्दस्य अर्थ वायु। वायु यदा प्रवहति तर्हि वायुद्वारा अर्थात मरुता कंपते, कंपनं कुरुते, कंपते वृक्षः। शीतोष्णाभ्यां मरुद्भ्यां शीशुः रक्षणीयः। यदा शीतवायु चलति, उष्णवायु प्रवहति, तर्हि शीतोष्णाभ्यां मरुद्भ्यां कः रक्षणीयः? शिशुः रक्षणीयः। शिशुः रक्षणीयः। प्रचण्डैः मरुद्भिः के उच्छलन्ति। प्रचण्डैः मरुद्भिः तरङ्गाः उच्छलन्ति। अब भवत्यः चिन्तयन्तु वैज्ञानिकदृष्ट्या यत् ये विद्वांसः वाक्यानि लिखितवन्तः कथं ते चिन्तनं कृतवन्तः, परिकल्पनां कृत्वा ते बहु शुद्धप्रयोगं यथा वयं पश्यामः लौकिकजीवने अपि लौकिकव्यवहारे प्रयोगं कुर्मः, तादृशं वाक्यमत्र विरचितमस्ति। अस्ति वा न? अतः कथं स्त्रीलिङ्ग शब्दस्य प्रयोगः भवति, कथं तृतीया विभक्तो चतुर्थी विभक्तो, अत्र साक्षात् उदाहरणं प्रस्तुतम् अस्ति। यथा मरुत् शब्दः, तर्हि मरुत् शब्दः कीदृशः शब्दः? तकारान्तः। तकारान्तः। मरुत् मरुतो मरुतः, मरुतः मरुतो मरुतः, मरुता मरुद्भ्यां मरुद्भिः एवं चलति। मरुता तृतीया एकवचने, मरुता मरुद्भ्यां मरुद्भिः। अग्रे सरित् तकारान्तः स्त्रीलिङ्ग शब्दः। सरिता सा, पठतु वाक्यं वदतु। सरिता सह आश्मः शोभते। सरिता
सरिता सह आश्रमः शोभते। हम्म सरिद्भ्यां प्रयागः शोभते। हम्म सरिद्भिः भारतं शोभते। पश्यतु भारते बह्व्यः सरिदः सरिदौ सरिदः प्रथमा एकवचने सरित् द्विवचने सरिदौ बहुवचने सरिदः तो भारते बह्व्यः बह्व्यः अनेकाः सरिदः सन्ति किन्तु भारतं कथं शोभते भारतं सरिद्भिः शोभते सरिद्भिः अत्र क्रिया आत्मनेपदी शोभते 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 भारतं शोभते भारतं कथं शोभते भारतं सरिद्भिः शोभते शोभते। प्रयागः कथं शोभते अथवा काभ्यां शोभते प्रयागः सरिद्भ्यां सरिद्भ्यां गंगा यमुना सरिद्भ्याम् अतः सरिद्भ्यां प्रयागः शोभते आश्रमः केन सह शोभते सरिता सह सरिता सह सरिता सह आश्रमः शोभते। हाँ विपरीतं प्रश्नः अपि विपरीतः अस्ति केन सह सरिता अति आश्रमः केन सह अति कया सह क्षम्यतां केन नहीं होगा यहाँ प्रश्न कया हो जाएगा क्यों कया अत्र स्त्रीलिंग। स्त्रीलिंग शब्दः अतः कया सह आश्रमः शोभते सरिता सह सरिता सह आश्रमः आश्रमः शोभते। कदाचित् अध्यापने अपि मम दोषः यदा भवति पुनः स्मरणे आयाति स्मृतिपटले ओ एवं वा अत्र एवं भवितव्यं मनुष्यः अस्मि अतः स्वभावः भवति दोषस्य स्वभावः भवति किन्तु दोषः वारं वारम् अङ्गीकारणीयः अर्थात् स्वकीय यदा कदाचित् यैकैः अपि यदा दोषः क्रियते यदि दोषम् अङ्गीकुर्मः तर्हि दोषस्य परिष्कारः निश्चयेन भविष्यति तर्हि कया सह आश्रमः शोभते सरिता सह आश्रमः शोभते काभ्यां सह अति काभ्यां प्रयागः शोभते सरिद्भ्यां प्रयागः शोभते सरिद्भ्यां प्रयागः शोभते। काभिः भारतं शोभते सरिद्भिः सरिद् भारतं शोभते शोभते। प्रश्नः अपि कर्तव्यः प्रश्नस्य ज्ञानम् अपि भवेत् सम्यक् करोतु प्रश्नम् एकवारम् एतेषां त्रयाणां वाक्यानाम् उपरि प्रश्नं करोतु पार्वती महोदय प्रश्नः अपि आगच्छेत् प्रश्नज्ञानम् आवश्यकं वदतु करोतु प्रश्नं का सह आश्रमः शोभते किं किं कया सह आश्रमः शोभते काभ्याम् अहम् उत्तरं वदामि भवती प्रश्नम् अहं पुनः वदतु कया सह आश्रमः शोभते सरिता सह आश्रमः शोभते काभ्यां प्रयागः शोभते सरिद्भ्यां प्रयागः शोभते काभिः भारतं शोभते सरिद्भिः भारतं शोभते अग्रे पूर्वं वाक्यं वदतु पुनः प्रश्नं करोतु शिवः भक्तम् आशिषा योजयति प्रश्नं करोतु कः भक्तम् आशिषा योजयति शिवः भक्तम् आशिषा योजयति माता पुत्रं पुत्रवधूं च आशीर्भ्यां योजयति का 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 पुत्रं पुत्रवधूं च आशीर्भ्यां योजयति माता पुत्रं पुत्रवधूं च आशीर्भ्यां योजयति के शिष्यान् आशीर्भिः योजयन्ति आम् ऋषयः शिष्यान् आशीर्भिः योजयन्ति इदानीं भवती का इति स्त्रीलिङ्गशब्दस्य प्रयोगं कृत्वा कया काभ्यां काभिः केवलं ध्यानं मस्तिष्के स्थापयतु ऋषयः केन के शिवः भक्तं कया कः अथवा कः भक्तं कः न केवलं नाम नीत्वा वदतु न नाम स्वीकृत्य शिवः भक्तं कत् वदतु
शिवः भक्तं कया शिवः योजयति? भक्तं कया योजयति? शिवः भक्तं आशिषा योजयति। माता पुत्रं पुत्रवधूं च काभ्यां योजयति? माता पुत्रं पुत्रवधूं च आशीर्भ्यां योजयति। ऋषयः शिष्यान् काभिः योजयन्ति? ऋषयः शिष्यान् आशीर्भिः योजयन्ति। सम्यक् अस्ति? हाँ? सम्यक्। इतोपि इतोपि एकः प्रश्नः भवितुं शक्यते, एकः भिन्नप्रकारेण। कथं जानाति? कथं कथम् इति करोतु। कथं? अव्ययपदम् अस्ति न, तस्यापि प्रयोगं कृत्वा वदतु। शिवः भक्तं कथं योजयति वदतु। शिवः भक्तं कथं योजयति? शिवः भक्तं आशिषा योजयति। माता पुत्रं पुत्रवधूं च कथं योजयति? माता पुत्रं पुत्रवधूं च आशीर्भ्यां योजयति। ऋषयः शिष्यान् कथं योजयन्ति? ऋषयः शिष्यान् आशीर्भिः योजयन्ति। किं साधु अस्ति न वा वाक्यं, वाक्यप्रयोगः? आमाम्। आम्, यतोहि कथम् अपि अव्ययपदं भवति। कथं तु इत्यस्य रूपं न चलति। किं चलति वा? न चलति। न, अतः कथम् अव्ययम् अस्ति। अव्ययं, तर्हि अव्ययं कर्तुं शक्यते। भिन्नभिन्नप्रकारेण प्रश्नं कर्तुं शक्नुमः। शिक्षणं नाम एका कला, स्वकीय अन्तःस्थलात् स्वहृदयेन मनसा पूर्णमनसा वयं पाठयामः, वयं पठामः भिन्नभिन्नप्रकारेण वैज्ञानिकदृष्ट्या। एवं नास्ति यद् कश्चन यथा पाठयति तथैव, एवं न। वयं भिन्नभिन्नप्रकारेण प्रश्नं कर्तुं शक्नुमः। कर्ता स्वतन्त्रः भवति, पाठकः स्वतन्त्रः भवति। अग्रे नपुंसकशब्दानां प्रयोगं कुर्मः। तृतीया विभक्तौ भक्तस्य तपसा कः प्रसीदति? भक्तस्य तपसा देवः प्रसीदति। एकः प्रश्नः तु अत्र कः प्रसीदति? देवः प्रसीदति। अब देवः कथं प्रसीदति? अरे देवः तपसा प्रसीदति। ओ एवं वा, देवः केन प्रसीदति? देवः तपसा प्रसीदति। अग्रे ज्ञानेन भक्त्या च इति तपोभ्यां मुक्तिः सुकरा। ज्ञानेन भक्त्या च इति तपोभ्यां का सुकरा? मुक्तिः सुकरा। पूर्णं वाक्यं ज्ञानेन भक्त्या च इति तपोभ्यां मुक्तिः सुकरा। ज्ञानेन भक्त्या च मुक्तिः सुकरा। सम्यक्। मुक्तिः कथं सुकरा? ज्ञानेन भक्त्या च इति तपोभ्यां मुक्तिः सुकरा। ओ शोभनम्। ज्ञानेन भक्त्या च तपो इति तपोभ्यां मुक्तिः सुकरा। पुनः प्रश्नः भवितुं शक्यते, काभ्यां काभ्यां मुक्तिः सुकरा? ज्ञानेन भक्त्या च इति तपोभ्यां मुक्तिः सुकरा। किं वयं भिन्नप्रकारेण कर्तुं शक्नुमः प्रश्नं? शक्नुमः। शोभनं। दानवानां तपोभिः के प्रसन्नाः? दानवानां तपोभिः देवाः प्रसन्नाः। देवाः कथं प्रसन्नाः? दानवानां तपोभिः देवाः प्रसन्नाः। दानवानां कैः देवाः प्रसन्नाः? दानवानां तपोभिः देवाः प्रसन्नाः। शोभनं। प्रश्नज्ञानकरणं बहु आवश्यकं। यदि वयं प्रश्नं निर्मातुं शक्नुमः तर्हि इतोपि स्पष्टता भवति। वारं वारं यदा वयं भिन्नभिन्नप्रकारेण यदा वयं प्रश्नं कुर्मः तर्हि अर्थस्य स्पष्टता भवति। एकः। द्वितीयः पक्षः प्रश्नकौशलेपि भवति दक्षः भविष्यति। तृतीयम् अर्थमपि अवगमिष्यति। विना प्रश्नेन कथम् अर्थः अवगम्यते?
तो प्रश्नः तु आवश्यकः अस्ति वा नास्ति? अस्ति सम्यक्। हलन्त शब्दानां तृतीया प्रयोगा एतानि वाक्यानि पठत। कानि वाक्यानि? अधः अधोलिखितानि यथा मरुता पठतु, वाक्यानि एतानि पठतु। मरुता कंपते लता, शीतोष्णाभ्यां मरुद्भ्यां स्वास्थ्यं प्रभावितम्। प्रचंडैः मरुद्भिः जीवनं दुष्करम्। धीमता सह परामृशतु। धीमद्भ्यां सह राजा आलोचयति। धीमद्भिः सभा सफला भवति। मन्त्रिणा सह सेनाध्यक्षः युद्धक्षेत्रं गच्छति। मन्त्रिभ्यां नृपतिः राजकार्यं निर्वहति। राष्ट्रपतिः मन्त्रिभिः शासनं चालयति। भवान् महता जनेन सह उपविशतु। महद्भ्यां भुजाभ्यां शोभते रामः। महद्भिः पुरुषैः शोभते सभा। इदानीम् अहं पठामि। राज्ञा राजधानी शोभते, राजाभ्यां सन्धिः क्रियते, राजभिः एषः देशः धन्यः अभवत्। इदानीम् अहं व्याख्यामि। किमस्ति? लौकिके अजन्ताः अपि शब्दाः, हलन्ताः अपि शब्दाः। किं सत्यम्? अहं सत्यं वदामि वा? सत्यं। तर्हि द्वयोः ज्ञानम् आवश्यकं। केवलम् अजन्तानाम् एव शब्दानां ज्ञानेन किं कार्यं चलिष्यति वा? नैव चलिष्यति। तेन न। हलन्ताः अपि आवश्यकः। किं केवल स्वरवर्णेन एव कार्यं चलति वा? नैव। व्यञ्जनस्य अपि आवश्यकता भवति। तो यथा व्यञ्जनस्य महत्त्वं तथैव स्वरस्य अपि। यथा अजन्तानां वयं विषये जानीमः, अजन्तानां प्रयोगं कुर्मः, रामशब्दस्य, फलशब्दस्य, ज्ञानशब्दस्य भिन्न, तो तथैव वयम् एतेषां प्रयोगम् अत्र अस्मिन् पुस्तके पश्यामः। तेन महान् लाभः भवति। महान् लाभः भवति। इतोपि एकः प्रश्नः अस्ति, अन्यस्मिन् कस्मिंश्चित् किं पुस्तके एवं दृश्यते वा प्रयोगः हलन्तानां? दृश्यते। कस्मिन् पुस्तके? अहं किं पृच्छामि? एतत् पुस्तकम् अतिरिच्य अन्यस्मिन् पुस्तके कुत्रापि एवम् अस्ति प्रयोगः? नास्ति। अतः अस्य पुस्तकस्य वैशिष्ट्यम् अस्ति। किम् अस्ति वा न? अस्ति। अतः बहु वैज्ञानिकदृष्ट्या, सूक्ष्मदृष्ट्या वयं वाक्यं पश्यामः, पुनः स्मरामः, प्रयोगं कुर्मः, नूतनशब्दानां निर्माणं कुर्मः, नूतनवाक्यानां निर्माणं कुर्मः। यथा अत्र पश्यतु, मरुता कंपते लता। यथा मरुता कंपते लता, अन्यत् वाक्यम् अपि तु वयं रचयितुं शक्नुमः। अन्यत् वाक्यं रचयतु, एकं वाक्यं वदतु। मरुता किं कंपते? किं केवलं मरुता लता एव कंपते वा? नैव। मरुता वृक्षः कंपते। किं संभवति? संभवति वाक्यं शोभनं निर्मातुं शक्नुमः। अग्रे मरुता किं कंपते? एकमेकं वाक्यं वदन्तु। वदतु। पश्यतु, मरुता पत्रं कंपते। मरुता पत्रं कंपते। सम्यक्। इतोपि वस्त्राणि। मरुता शाखा कंपते। शाखा। मरुता वस्त्राणि कंपते।
मरुता ध्वजा कंपते वस्त्राणि कंपन्ते। कंपन्ते अस्तु आमाम् इतोपि बहु सम्यक् मरुता लता कंपते आमां वदतु मीना महोदय शोभनम्। अग्रे शीतोष्णाभ्यां मरुद्भ्यां स्वास्थ्यं प्रभावितम्। शीतोष्णाभ्यां मरुद्भ्यां केवलं स्वास्थ्यमेव प्रभावितं भवति वा अन्यत् अपि भवितुं शक्यते किम्? यदा नूतनं वाक्यं वयं रचयामः तदा अस्माकं मनसि एते हलन्त शब्दाः स्थिराः भवन्ति अर्थात् सुदृढाः भवन्ति, वाक्यानि सुदृढानि भवन्ति। अतः नूतन अपि वाक्यं निर्मामः वदामः। स्त्रीलिंगे सरिता शोभते नगरम। सरिता शोभते नगरम। नगरम कथम शोभते? पूर्वं तो प्रथमः प्रश्नः, नगरम कथम शोभते? नगरं सरिता शोभते शोभनम्। ध्वनि आगच्छति? सरिता शोभते नगरम्। कस्मात् गृहात् आगच्छति ध्वनि? म्यूट् करोतु। ध्वनि न आगच्छति। शोभनम्। अत्र नूतनमपि वाक्यं निर्मातुं वयं शक्नुमः। यथा सरिता शोभते नगरं। सरिता किं किं शोभते? हरिद्वारं? हरिद्वारं शोभते वा सरिता? सरिता हरिद्वारं शोभते। सरिता किं किं शोभते सरिता? प्रयागः शोभते? सरिता प्रयागः शोभते। भारतं शोभते। उत्तमम्। सरिता सरिद्भ्यां सरिद्भिः। कटकनगरं सरिद्भ्यां परिवेष्टितम् अस्ति। मीना महोदय अस्ति? नास्ति। वयं सरिद्भिः कृषिकार्यं कुर्मः। अस्ति वा? नास्ति। चिन्ता मास्तु। नास्ति। अस्तु चिन्ता मास्तु। परिवेष्टितं नाम आवृतं। कटकनगरम् आवृतं परिवेष्टितं कथं परिवेष्टितं? सरिद्भ्यां। वयं सरिद्भिः कृषिकार्यं कुर्मः। सरिद्भिः अर्थात् नदीभिः। सरिद्भिः अर्थात् नदीभिः। नदीभिः कृषिकार्यं कुर्मः। किं किं कुर्मः नदीभिः वयं सरिद्भिः? सरिद्भिः कृषिकार्यं कुर्मः। गृहकार्यं सिंचनं कुर्मः। कृषिसिंचनं कुर्मः। वृक्षारोपणं वृक्षे जलसिंचनं कुर्मः। वृक्षसिंचनं कृषिसिंचनं शोभनं कृषिकार्यम् अस्ति एव मुख्य उदाहरणम्। अग्रे नपुंसक शब्दानां प्रयोगं करोतु। वाक्यं वदतु। अहं बृहता पात्रेण जलम् आनयामि। कर्मकरौ बृहद्भ्यां पात्राभ्यां तण्डुलान् आनयतः। पूजकाः बृहद्भिः पात्रैः प्रसादं वितरन्ति। मनसा चिन्तितं कर्म मनसा न प्रकाशयेत्। सुहृदो मनुभ्यां मैत्री शोभते नराणां शुद्धै मनोभिः ऐक्यं जायते। बहु सम्यक् अत्र वाक्यं विरचितं। सुचिन्तितं सुकल्पितं विलिखितं प्रयुक्तं। बहु सम्यक्। बृहता बृहत् बृहति बृहन्ति। बृहत् बृहति बृहन्ति। बृहता बृहद्भ्यां बृहद्भिः। पात्रं पात्रेण। यल्लिङ्गं यद्वचनं या च विभक्ति विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्ति विशेषणस्यापि। अर्थात् विशेष्यपदं चिन्तयन्तु। कस्मिन् लिङ्गे अस्ति, कस्यां विभक्तो अस्ति, कस्मिन् वचने अस्ति,
यस्मिन् लिंगे यस्यां विभक्तो यस्मिन् वचने किं पदं भवति? विशेष पदं। किं पदं? विशेष पदम। तस्मिन् एव लिंगे तस्मिन् एव वचने तस्यां एव विभक्तौ विशेषणम् अपि भवति। अत्र विशेष्य पदम् अस्ति पात्रम्। क्षम्यतां, जलं, जलम् अस्ति, जलं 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 विशेष्य पदं। जलं कीदृशं पदम् अस्ति? विशेष्य पदम। तर्हि जलं बृहता आने अहं बृहता क्षम्यतां पात्रम् आम् पात्रमस्ति विशेष्य विशेष्यं। तर्हि विशेष्यपदं पात्रं कस्मिन् लिङ्गे अस्ति? नपुंसकलिङ्गे अस्ति। सम्यक्। कस्मिन् वचने अस्ति? एकवचने अस्ति। कस्यां विभक्तो अस्ति? तृतीयायां। तृतीयायां विभक्तो। सम्यक्। अतएव विशेषणपदम् अत्र बृहतापि तृतीया विभक्तो एकवचने अस्ति। बृहता पात्रेण। तथैव पात्राभ्याम् अत्र द्विवचने अतः बृहद्भ्याम् पात्राभ्याम्। पुनः पात्रैः बहुवचनं बृहद्भिः। यतोहि बृहत् शब्दस्य रूपमेवमेव चलति। यथा चलिष्यति तथा प्रयोगः भविष्यति। एवं न भाई अत्र पात्रैः अस्ति तर्हि अत्रापि बृहतैः भवति। न बृहतैः कदापि न भविष्यति। बृहद्भिः एव भविष्यति। यतोहि बृहत् शब्दस्य रूपम् एवमेव चलति। बृहत् बृहति बृहत् बृहत् बृहति बृहद्भ्यां बृहद्भिः। पात्रेण पात्राभ्यां पात्रैः। सम्यक् वा? सम्यक्। अतएव विशेष्यानुसारेण विशेष्य यथा यस्यां विभक्तो तथैव वदामि। विशेष्यम् अनुसरति विशेषणं। विशेषणं विशेष्यम् अनुसरति। अर्थः अवगम्यते? विशेषण किसका अनुसरण करता है? विशेष्य का। विशेष्य का। बिल्कुल। मनसा चिंतितं कर्म वचसा न प्रकाशयेत्। अत्र विशेष्य पदं किम् अस्ति? कर्म। वचसा वचसा मनसा अस्ति न। चिंतितं कर्म वचसा न प्रकाशति। मनसा चिंतितं कर्म वचसा न प्रकाशति। यदि अत्र प्रश्नं करोमि विशेष विशेषणस्य अत्र एवम् अस्ति। कर्म शब्द अस्ति न मूल। कीदृशं कर्म? चिंतितं कर्म। कीदृशं कर्म? मनसा चिंतितं। हाँ, तत्र तस्मिन् तु आगच्छामि एव। विशेष विशेषणं यत्र यथा अत्र बृहता पात्रेण तु वचसापि अस्ति मनसापि अस्ति। किन्तु इतोपि एकं तु अत्रापि कर्म अस्ति न। यथा कर्म एतदपि विशेषपदम्। एतदनुसारं चिन्तितं कर्म वचसा न प्रकाशयेत्। अतः सर्वदा मनसा चिन्तयन्तु किन्तु साक्षात् न प्रकाशयन्तु। पूर्वं चिन्तनं कुर्वन्तु, चिन्तने दक्षाः भवन्तु, किन्तु वचसा सर्वदा न प्रकाशयेत्। झटिति यदि मनसा चिन्तनं कुर्मः तर्हि मनसा चिन्तितं कर्म कदापि वचसा न प्रकाशयेत्। सुहृदो मनोभ्यां। मनः शब्दः अस्ति खलु। मनः मनसि मनांसि मनसि मनसा मनोभिः मनसा तृतीया एकवचने द्विवचने मनोभ्यां मनोभिः। सुहृदोः मनोभ्यां मैत्री शोभते। कयोः मैत्री शोभते? सुहृदोः। काभ्यां शोभते मैत्री? सुहृदोः मनोभ्यां मैत्री शोभते। मैत्री कथं शोभते? मैत्री कथं शोभते? मैत्री सुहृदोः मनोभ्यां शोभते। हाँ, मित्रता जो है मित्रों की मन से है ना। मन से दो मनों के मिलने से ही तो सुशोभित होती है। तू मैत्री सुहृदोः मनोभ्यां शोभते।
हम्म, नराणां शुद्धैः मनोभिः ऐक्यं जायते। नराणां शुद्धैः मनोभिः किं जायते? नराणां शुद्धैः मनोभिः ऐक्यं जायते। शोभनम्। नराणां शुद्धैः मनोभिः, अत्र ध्यानं दातव्यम्। अत्र विशेषपदमस्ति मनोभिः, विशेषणं पदं शुद्धैः। शुद्धैः तर्हि मनोभिः तृतीया एकवचने अति बहुवचने तो शुद्धैः अपि बहुवचने, शुद्धे बहुवचने। अपि बहुवचने तर्हि तृतीया विशेषणम् विभक्ति। अनुसरति विशेष्यस्य अति विशेष्यस्यां विशेष्यपदं तृतीया विभक्तो बहुवचने। सम्यक्। प्रश्नम् एकवारं सम्यक्। करोतु। अन्तिमस्य वाक्यस्य प्रश्नं करोतु महोदय। हम्म, भिन्न भिन्न प्रकारेण करोतु। मनसा चिन्तितं कर्म कथं न प्रकाशयेत्। शोभनं। मनसा चिन्तितं कर्म वाचा न प्रकाशयेत्। सुहृदोः कथं मैत्री शोभते। सुहृदोः मनोभ्यां मैत्री शोभते। नराणां शुद्धैः कथं ऐक्यं जायते। नराणां शुद्धैः मनोभिः ऐक्यं जायते। मनसा चिन्तितं कर्म केन न प्रकाशयेत्। सम्यक् अस्ति वा? अत्रापि केन पश्यतु, केन प्रथमे एव प्रश्नं करोतु न, केन चिन्तितं कर्म केन न प्रकाशयेत् वदतु। ह? केन भविष्यति न नपुंसके, केन काभ्यां नपुंसके। कै। तर्हि हाँ। केन चिन्तितं कर्म वदतु। केन चिन्तितं कर्म केन न केन प्रकाशयेत्। चिन्तितं कर्म केन न प्रकाशयेत्। प्रश्नं एवमेव हाँ, किथं किससे कर्तुं केन, शक्नोमि। तर्हि मनसा केन नहीं भवि होगा प्रश्न। यदि पश्यतु किं शब्दस्य नपुंसके तृतीया एकवचने किं भवति केन। केन? केन चिन्तितं कर्म तो मनसा चिन्तितं कर्म। एकः प्रश्नः एवं भवितुं शक्यते, केन चिन्तितं कर्म केन न प्रकाशयेत्। तो मनसा चिन्तितं कर्म वचसा न प्रकाशयेत्। किन्तु उभयं साधु अस्ति। वचसा किन्तु वचः शब्दः कीदृशः अस्ति? तृतीया विभक्ति। वचांसि वचः वचसि वचांसि वचांसि न नपुंसकलिङ्गे सकारान्तः अस्ति न वचस् शब्दः। सकारान्त वचस्। वचांसि वाक् शब्दः अस्ति स्त्रीलिङ्गे, वाक् वाचो वाच न वाक्। वाक् अस्ति स्त्रीलिङ्गे। अहमपि प्रातिपदिकं वाच्। प्रतिपदिकम् अस्ति वाच् अस्ति, तस्य वाच्। चकारस्य क वर्गः भवति चकारान्। वाक्। चकार भवति वाक् वाचो वाच, अन्तिमे च आगच्छति। शोभनम्। एवं प्रकारेण अत्र पर्यन्तं वयम् अभ्यासं कृतवन्तः। अग्रिमे पुनः एतेषां वयम् उच्चारणं कुर्मः। किञ्चित् पश्यामि अहम् उत्तरपर्यन्तं कथम् अस्ति, कीदृशम् अस्ति। समीचीनम्। अत्र केवलम् एकवारम् उच्चारणं कर्तुं हलन्त शब्दानां तृतीया रूपाणि। तकारान्तः अस्ति न मरुत् शब्दः, मरुता मरुद्भ्यां मरुद्भिः। धीमत् शब्दः तकारान्तः, धीमता धीमद्भ्यां धीमद्भिः। महत् शब्दः तकारान्तः, महता महद्भ्यां महद्भिः। पुल्लिङ्ग् एते पुल्लिङ्ग् शब्दः। मन्त्री शब्दः नकारान्तः, मन्त्रिणा मन्त्रिभ्यां मन्त्रिभिः। राजन् शब्दः नकारान्तः, राज्ञा राजभ्यां राजभिः। बहु शोभनम्। श्वः पठामः विस्तृतरूपेण, लघुरूपेण किञ्चित् पठामः, तर्हि सम्यक् भवति। एकस्मिन् एव दिने सर्वं ज्ञानं न भवति। किं भो? अति सर्वत्र वर्जयेत्। बहु शोभनम्। तर्हि शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। शुभरात्रि। पुनर्मिलामः। तो साथियों, इस प्रकार से फिर हम लोग
कल मिलते हैं। आज के लिए इतना ही। नमः संस्कृताय। पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे, अधिक से अधिक इसे प्रचार करेंगे, प्रसार करेंगे। आज के लिए इतना ही। नमो नमः।